दशकं 16 नरनारायणयोः अवतारः दक्षयागः च। दक्षो विरिञ्चतनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावम् यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौगाः दैत्यं सहस्रकवचं कवचैपरीतं साहस्रवत्सरतपःसमराभिलव्यैः पर्यायनिर्मिततपःसमरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम् अन्वाचरन् उपदिशन् अपि मोक्षधर्मं त्वं भ्रातृमान् बदरिका शममद्यवात्सीः शक्रोत ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विन्द्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयात जगदे मृदुहासभाजा भीत्यालमङ्गजवसन्तसुराङ्गनावो मन्मानसं तु ह्यजुषत्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामतैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलै किल मोहमापुः दत्तां त्वया च जगृहु स्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीं तां दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोदिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोन्धो नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्ध स भवत्तनुमेव शर्वं यज्ञे च वैरपि शुने स्वसुतां यमानीत् क्रुद्धेशमर्दितमखः तु कृत्तशीर्षः देवप्रसादितहराद् अथ लब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।